श्रीनवनागस्तोत्र। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां सायङ्काले पठे नित्यं प्रातःकाले विशेषतः
तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायङ्काले पठे नित्यं प्रातःकाले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मनां। सायङ्काले पठे नित्यं प्रातःकाले विशेषतः तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। श्री नागदेवता गायत्री मंत्र। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। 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 ॐ नवकुलाय विद्महे विषदन्ताय धीमहि
तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे
विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्।
ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि
तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो नागः प्रचोदयात्।